श्रीहरये नमः। दशगा 11 हिरण्यकशिपु हिरण्याक्ष जननम्। वृत्तम् उपेन्द्रवज्रा उपजाति। क्रमेण सर्गे परिवर्धमाने कथाभिदिव्यासनगादयस्ते भवद्विलोकाय विकुण्डलोकं प्रभेदिरे मारुतमन्तिरेश मनोज्ञनैः श्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमं तं भवतो निकेतं मुनीश्वरा प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनं विविक्षून् द्वास्तौ जयस्तान् विजयोऽप्यरुन्ता तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवां दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष गगेश्वरां सार्पितचारुबाहुः आनन्दयं स्थानविराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावतः पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्मामुपेतम् इत्यातकृपं न्यगादीः त्वदीयभृत्यावत काश्यपात्तौ सुरारिवीरावुदितौ दिदौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वकशिपु किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नादमशेषलोकं वृषा न्यरुन्दां निजवासनान्तौ तयोर्हिरण्याक्ष महासुरेन्द्रो रणाय धावन्ननवाप्तवैरी भवत्प्रियां क्ष्मां सलिले निमज्य चचार गर्वाद्विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयंस्त्वां भक्तैकदृश्य सकृपानिधे त्वं निरुन्तिरोगान् मरुदालयेश। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा नारायण अखिलगुरो भगवन्नमस्ते। श्रीहरये नमः। दशगा 12 वराह अवतारम्। वृत्तं वसन्ततिलकम्। स्वायम्भुवो मनुरथो जनसर्गशीलो दृष्ट्वा महीम् असमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगं व्यचिन्तीद् हा हा विभो जलमहं न्यपिबं पुरस्ताद् अद्याभिमज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं यतोऽस्य नासापुडात् समभव शिशुकोलरूपी अङ्कुष्टमात्र वपुरुत्पदितः पुरस्ताद् भूयोऽथ कुम्भिसदृश समजृम्पतास्त्वम् अभ्रे तदाविदमुदीक्ष्य भवन्तमुच्चैः विस्मेरतां विधिरगात् सह सूनुभिस्वैः कोसावचिन्त्य महिमा किडिरुत्थितो मे नासापुडात् किमु भवेदजिदस्य माया इत्थं विचिन्तयदि दातरि शैलमात्रः सद्यो भवन् किल जगर्जित घोरघोरम् तं ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुनुहुर्भवन्तम्
तत्स्तोत्रहर्षुलमना परिणद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुख घोरघोणः तूर्णप्रदीर्णजलदः परिपूर्णदर्शना स्तोत्रन्मुनीन् शिशिरयन्नवतेरितत्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रं भ्राम्य तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्तान् आकम्बयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वा त दैत्यहतकेन रसातलान्ते सम्वेशितां जडिति कूडकिडिर्विभो त्वम् आपादुकान् विगणय्य सुरारिखेडान् दंष्ट्राङ्गुरेण वसुधामददा सलीलम् अभ्युद्धरन्नथधरां दशनाग्रलग्नमुस्ताङ्गुराङ्गिद इवादिगपीवरात्मा उद्धूतघोरसलिला जलधेरुदञ्जन् क्रीडावराहवपुरीश्वर पाहि रोगाद्। गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन्नमस्ते। श्रीहरे नमः। दशका 13 हिरण्याक्षवधं वृत्तं शिखरिणी। हिरण्याक्षं तावत् वरदभवदन्वेषणपरं चरन्तं साम्वर्ते पयसि निजजङ्का परिमिते भवद्भक्तो गत्वा कपटपडुदीर्नारदमुनिः शनैरुचेनन्दन् धनुजमभिनिन्दं स्तव बलम् समायावी विष्णुर्हरति भवदीयां वसुमती प्रभो कष्टं कष्टं किमिदमिति तेनाभिगतितः नदन् क्वासौ क्वासाविति समुनिना दर्शितपथाः भवन्तं सम्प्रापत् धरणिधरमुद्यन्तमुदगाद् अहो अरण्योऽयं मृगैः हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दिदिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्ता मृदविदौ गदापाणौ दैत्ये त्वमभिः गृहीतो नतगदो नियुद्धेन क्रीडन् घडघडरवोद्गुष्टवियदा रणालोकौत्सुक्याद् मिलति सुरसङ्के धृतममुं निरुन्त्यासन्त्यातः प्रथममिति दात्रा जगदीशे गदोन्मर्दे तस्मिन् तव खलु गदायां दिदिभुवो गदाघाताद् भूमौ झटिति पतितायामहभोः मृदुस्मेरास्यस्त्वं धनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानो रुरुचिषे ततः शूलं कालप्रतिमऋषि दैत्ये विसृजति त्वयि चिन्दत्येनद् करकलितचक्रप्रहरणाद् समारुष्टो मुष्ट्या सकलु विदुदं त्वां समतनोत् गळन्माये मायाः त्वयि किल जगन्मोहनकरी भवच्चक्रज्योतिष्कणलवनिपादेन विदुते ततो मायाचक्रे विततघनरोषान्धमनसं गरिष्ठाभिमुष्टिप्रहृतिभिरभिघ्नं दमसुरं स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपातप्रमथितो
गलद्रक्तो वग्द्राद् अपतदृषिभिः श्लाघितः ते तदा त्वामुद्दाम प्रमदवरविद्योतिहृदयाः मुनीन्द्रासान्त्राभिः स्तुतिभिरनुवन् अध्वरतनुम् त्वचि चन्दो रोमस्वभिकुशगणचक्षुषिद्गृदम् चतुर्होतारोऽङ्ग्रौ सृगविवदने चोदरैडा गृहाजिह्वायां ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदगलदेशेऽप्युपसतः मुनीन्द्रैरित्यादि स्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्त्यारोगं मे सकलमपि वातालयपते। गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन्नमस्ते। श्रीहरये नमः। दशका 14 कपिल अवतार वृत्तं वसन्तमालिका। समनुस्मृततावकाङ्घ्रियुग्मः समनुपङ्कजसम्भवाङ्गजन्मा निजमन्दरमन्दराय हीनं चरितं ते कथयन् सुखं निनाय। समये खलु तत्र कर्धमाख्यो द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवंस्त्वामयुतं समासिषेवे। गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितो लसिताननं विभो त्वं वपुराविष्कुरुषे स्म कर्धमाय। स्तुवते पुलकावृदाय तस्मै मनुपुत्रीं दयितां न वापि पुत्रीः कपिलञ्जसुतं स्वमेव पश्चाद् स्वगतिं चाप्यनुगृह्य निर्गतो भूः। समनुशतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात्कर्दममागधिप्रतीक्षम्। मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्धमोऽसौ भवदर्चननिर्वृतोऽपि तस्या दृढशुश्रूषणया ददौ प्रसादम्। स पुनस्त्वदुपासनप्रभावाद् दयिता कामकृते कृते विमानी वनिताकुलसङ्कुलो नवात्मा व्यहरत् देवपतेषु देवहूत्या। शतवर्षमथ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुको न्यवासीद्। निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्यां कपिलस्त्वमजायता जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां। वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मग वायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौगाद्। गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन्नमस्ते। श्रीहरये नमः। दशका 50 कपिल उपदेशं वृत्तं शिखरिणी। मतिरिह गुणसक्ता बन्धकृत्तेष्वसक्ता त्वमृतकृतुपरुन्दे भक्तियोगस्तु शक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यै न्यगादी।
प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यभिहृतविदशाक्षि पूरुषः पञ्चविंशः इति विदितविभागो मुच्यतेऽसौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यैज्ञगादीः प्रकृतिगतगुणौघैः नाच्यते पूरुषोऽयं यदि तु सजति तस्या तद्गुणास्तं भजेरमदनुभजन तत्त्वालोचनैः साप्यपेयाद् कपिलतनुरिति त्वं देवहूत्यैज्ञगादीः विमलमतिरुपातैः आसनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्गं रुचितुलिदत्तमालं शीलयेदानुवेलं कपिलतनुरिति त्वं देवहूत्यैज्ञगादीः मम गुणगणलीला कर्णनैकीर्तनाद्यैः मयि सुरसरिदोग प्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यैज्ञगादीः अहह बहुलहिंसा सञ्चिदार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशदिः गृहसक्तो यातना मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यैज्ञगादीः युवति जडरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोलङ्घ्य बाल्यं पुनरभिपदमुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यैज्ञगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाद्वोपगामी मयि निहितमकामं कर्मतूतः पदार्थं कपिलतनुरिति त्वं देवहूत्यैज्ञगादीः इति सुविदितवेद्या देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्गैः विमलमतिरतासौ भक्तियोगेन मुक्ता त्वमभिजनहितार्थं वर्तसे प्रागुदीच्या परम किमु बहुक्त्या त्वत्पदाम्बोजभक्तिं सकलभयविनेत्री सर्वकामोपनेत्री वदसि खलु दृढं त्वं तद्विदूयामयान्मे गुरुपवनपुरेश त्वय्युपादत्स्वभक्तिं गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते।